हरि सौन्दर्यलहरी सौन्दर्यलहरीकर्त्रे सर्वमङ्गलदायिने शङ्कराचार्यवत्याय यदिराजाय ते नमः त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमभिषङ्गे हृदमभूत् यदेतत्त्वद्रूपम् सकलमरुणाभं त्रिनयनं कुजाभ्यामानम्रं कुटिलशिचूडालमकुटं जगत्सुदेधाता हरिरवधिरुद्रः हरिरवदिरुद्रहच्छपयते, तिरस्कुर्वन्नेतत् स्वमपि बपुरीशस्तिरयति सदा पूर्वस्सर्वं च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत्पूजा पूजा, पूजा तव चरणयोज्या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येदेश्यत मुकुलिदकरोत्तं समकुटाः विरिञ्जिह्ञ्चत्वं प्रजदि हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो यादिनिधनं वितन्त्री माहेन्द्री विदतिरभिसम्मिलितदृशा महासंहार्येऽस्मिन् विहरति सदि त्वत्पदिरसौ जपो जल्पः शिल्पं सकलमभिमुद्राविरचना गधिप्रादक्षिण्यक्रमणमशनाद्याहुदिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपद्या पर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभय जरामृत्युहरिणीं विपन्द्यन्दे विश्वे विधिशदमखाद्यादिविशदः यर्कराळं यक्षेळं कबलिदवदःकालकलना न शम्भोस्तन्मूलं तव जननिताटङ्गमहिमा किरीटं वैरिञ्जं परिहरपुरःकैडभिदः कठोरे कोटीरे स्खलसि जहि मकुटं। प्रनम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थानि तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः भी, गृणिभिरणिमाद्याभिरभितो निषेभ्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य तृणयनसमृद्धिं त्रिनयतो महासंवर्ताग्निः विरचयदि नीराजनविधिं तन्त्रैः सकलमभिसन्दाय भुवनं स्थिदस्तत्तः सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धाद् अखिलपुरुषार्थैकघटनास्वतन्त्रं ते तन्त्रं क्षिदितलमवातीतरदिदम् शिवशक्तिः कामः चिदिरधरविशीदकिरणः स्मरो हंसश्चक्रः तदनुच परामारहरयः अमी हृल्लेखाभिः तिसृभिरवसानीषु घटिताः भजन् देवर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीम् त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधिमहाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्दः सुरभिगृधाराहु दिश श्रीमहादिव्यै नमः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च चा। न्यूनानि चातिरिक्तानि परमेश्वरी अपराधसहस्राणि क्रियन् देहन्निशं मया दासोऽयमिति मां मत्वा परमेश्वरी अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष महेश्वरी हरि ओं दत्सत श्रीमहादेव्यार्पणम्